करिष्यामि तथा करोतु भवान्। चंद्रगुप्त से मंत्री चाणक्य एतदस्य गृहम् अत्र तैलदीपः समीपे पीठं पुस्तकानि धनं कुत्र अत्र तु नास्ति इति प्रकोष्ठं प्रविशामः। कम्बलाः समीपे सन्ति तथापि भवान् किमर्थम् उपयोगं न करोति? कम्बलाः समीपे एवं सन्ति तथापि एष महाशय स्वयं कम्बलस्य उपयोगं न करोति, पुनश्च अधः शयनं करोति आश्रयम्। तर्हि चाणक्य पृच्छम ज्ञानव्य तस्य रहस्यम्। एतत् अस्माकं साहसम्। आर्य किमर्थम् उपयोग न करोति? एते कम्बला मम कृते न दरिद्रजनाना यत् वस्तु उपयोग तस्य नास्ति पापम्।